प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं मृदुलमौक्तिकशोभिनास्यम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलपालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्ली रत्नाङ्गुलीयलसदङ्गुळि पल्लवाढ्याम् माणिक्यहेमवलयाङ्गद शोभमानां पुण्ड्रेक्षु चापकुसुमेषु सृणीदधानाम् प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादि सुरनायकपूजनीयम् पद्माङ्कुशध्वज सुदर्शन लाञ्छनाढ्यम् प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेद्य विभवां करुणानवद्यां विश्वस्य सृष्टिविलय स्थितिहेतुभूतां विश्वेश्वरीं निगमवाङ्मनसोऽतिदूराम् प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम्। इति श्रीमत्शङ्कर भगवत्पादाचार्य विरचितं ललिता पंचकम्।